अथ श्री कवच प्रारम्भ ॐ नमो श्रीगुरुदत्तं दत्तव जगद्गुरुं निष्कलनिर्गुणं वन्दे श्रीदत्तात्रेया नमस्ते सुरेशैर्ववन्दितदेव त्रिलोकलोकवन्दितम् हरिहरात्मभुवन्द्य दत्तात्रेया नमस्ते ब्रह्मलोकेषु भूतेषु शङ्खचक्रगदाधरं पाणिपात्रधरदेव दत्तात्रेया नमस्ते निर्मलरक्तवर्णं च सुन्दरस्वाङ्गशोभितम् सुलोचनविशालाक्षे दत्तात्रेया नमस्ते विभूतिशोभितदेह आर्केयूरराजितम् अनन्यकरुणाकार दत्तात्रेया नमस्ते विभूतिशोभितभाल जटामुकुटमण्डितम् कुण्डलो कुण्डलोकर्णे दत्तात्रेया नमस्ते प्रसन्नवदन देवं भक्तिमुक्तिप्रदायकम् वा नमामि मामि दत्तात्रेया नमस्ते राजराज राज महाराज पार्थवीर्यवरप्रदम् सुभद्रभद्रकल्याण ददतात्रेया नमस्ते अनुसयुदराजात आत्रिमुनिसमुद्भवं विरक्तयोगिबीरिन्द्रेय ददतात्रेया नमस्ते दिगम्बरदनुश्रेष्ट ब्रह्मचारी प्रतिष्ठितं भिक्षु च दण्डिन चैव ददतात्रेया नमस्ते कदा योगे कदा भोगे बालिलाभिशोभितं दशनरत्नपङ्क्ति च ददत्तात्रेया नमस्ते भूतबादावयोस्माद गृहपीडाविनाशकं दारिद्रवसनहारं दत्तात्रेया नमस्ते चतुर्दशागुग्रसे जन्ममार्गशिशेषु भे यश्च तं तारकं वन्दे दत्तात्रेया नमस्ते रगृत्पलदलपादं सर्वतीर्थप्रकाशकं वन्दितयोगेऽभि सर्वे दत्तात्रेया नमस्ते ज्ञानि साक्षिन देवं। देव कतिर्मोक्षप्रदायकम् आत्मभुवं वरं कृष्णं दत्तात्रेय नमस्ते प्रगुते मधुरे वाक्ये दत्तात्रेयस्ति परे साक्षात् स्वयं ब्रह्मा दत्तात्रेय नमस्ते प्राणिना सर्वजातीनां कर्मपाशप्रभञ्जकम् दत्ततात्रेयस्तिस्तोत्र सर्वकार्यविधायकम् अपुत्रो लभते पुत्र धनधान्यसमिन्वितं राजमान्ये भवे लक्ष्मीर्प्राप्त लभते क्षणात् स्त्रिसन्ध्याजपमानश्च दत्ततात्रेयस्ति परं तस्य रुग्भयनास्ति भवेत् पुष्पाण्णादाकीयाश्चा ईशाश्चाब्रह्मरक्षाश्च श्रोत्रश्रवणमात्रेण नाश्यति नात्र संशय एकविशन्ति श्लोकान्नाय सहस्रपठेन्नर रायताप्रातरुतायां साक्षाद्देवय पश्यन्ति इति श्रीदत्तात्रेयकवच सम्पूर्णम् مہاراج کی جے